अथ श्रीसुब्रह्मण्य अष्टोत्तरशतनामस्तोत्रम्। स्कन्दो गुहषण्मुखश्च पालनेत्रसुतप्रभुः पिङ्गलकृतिकासूनुः शिखिवाहो द्विषड्भुजः द्विषण्नेत्रशक्तिधरः पिशिताशाप्रभञ्जनः तारकासुरसंहारी रक्षोबलविमर्दनः मत्तः प्रमत्तोन्मत्तश्च सुरसैन्यसुरक्षकः देवसेनापतिप्राज्ञः कृपालो भक्तवत्सलः उमासुतशक्तिधरः कुमारः क्रौञ्चधारिणं सेनानिरग्निजन्मा च विशाखशङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तमूर्तिरक्षोभ्यः पार्वतीप्रियनन्दनः गङ्गासुतश्यरोद्भूत अहूतः पावकात्मजः ज्यम्बः प्रज्यम्बः उज्जम्बः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्णः पञ्चवर्णः प्रजापतिरः स्मृतिः अग्निगर्भस्य गर्भो विश्वरेतात्सुरारिः हरिद्वर्णः शुभकरो वटुश्च पटुवेशभृत् पूषागभस्तिर्गहनो चन्द्रवर्णकलाधरः मायाधरो महामाही कैवल्यशङ्करात्मजः विश्वयोनिरमेयात्मा तेजोयोनिरनामयः परमेष्टि परब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्याभर्ता च महासारस्वतवृतः आश्रिताखिलदाता च चोरघ्नो रोगनाशनः अनन्तमूर्तिरानन्द शिखण्डीकृतकेतनः डम्बः परमडम्बश्च महाडम्भो वृषाकपिः कारणोत्पत्तिदेहश्च कारणातीतविग्रहः अनीश्वरो मृतप्राणः प्राणायामपरायणः विरुद्धहन्तवीरघ्नो रक्तश्यामगलोपित च सुब्रह्मण्यो गुहप्रीतः ब्रह्मण्यो ब्राह्मणप्रियः इति श्रीसुब्रह्मण्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।